सर्वेभ्यः नमस्कारः। मम नाम चार्वी आर्। वयं चतुर्थकक्षायाः छात्राः। एकः काकः अस्ति। काकस्य पिपासा अस्ति। काकः तत्र पश्यति, जलं नास्ति, अत्र पश्यति, जलं नास्ति। सः सर्वत्र पश्यति, कुत्रापि जलं नास्ति। काकः एकं वनं गच्छति। सः एकं घटं पश्यति। घटे किञ्चित् जलम् अस्ति। काकः चिन्तयति, कथम् अहं जलं पिबामि? काकः एकम् उपायं करोति। काकः शिलाखण्डं स्वीकरोति, घटे स्थापयति, जलम् उपरि आगच्छति। काकः पुनः शिलाखण्डं स्थापयति, जलम् उपरि आगच्छति। काकः जलं पिबाति। काकः सन्तोषेण गच्छति।